अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। जनजातीय गौरव दिवसः अद्य। प्रधानमन्त्री नरेन्द्र मोदी बिहारस्य जमुई क्षेत्रे भगवतः बिरसा मुण्डा इत्यस्य जन्मजयन्त्युत्सवे तत्र सम्बोधनं कुर्यात्। तत्र सार्धसहस्रकोटिरूप्यकाणाम् अपि परियोजनानाम् असौ प्रारम्भं कुर्यात्। गृहमन्त्री अमित शाह महायुतिनेतारः च एकवारं पुनः महाराष्ट्रस्य निर्वाचनरणे प्रवेशं कुर्युः। कांग्रेस दलेन सह MVA इत्यस्य सामर्थ्यं तत्र दृष्टिङ्गतं स्यात्। तत्रैव राज ठाकरेः मनसे इत्यस्य घोषणापत्रं विमोचयेत्। राजधान्यां दिल्ल्यां विषाक्तवायुकारणात् अद्य प्रवर्तमानं ग्रैप 3 इति श्रेणीकृत प्रतिक्रिया कार्याचरण योजना। अग्रिमनिर्देशं यावत् सर्वेषु अपि प्राथमिकविद्यालयेषु अन्तर्जालकक्षाः समारप्स्यन्ते। श्रीलङ्कादेशस्य सामान्यनिर्वाचने राष्ट्रपतेः दिसानायकेः दृढत्वेन अग्रतां भजते। शासनारूढदलं NPP इति महाविजयं प्रतिगच्छति। अथ कार्तिकपूर्णिमावसरे अद्य काश्याम् अत्युत्साहेन आचरिष्यते देवदीपावलीपर्व। गुरुनानकदेवस्य प्रकाशपर्वणि गुरुद्वारेषु तावत् विशेषसङ्कीर्तनस्य समायोजनम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य जनजातीय गौरव दिवसं समाचरितुं बिहारस्य जमुई स्थलं प्रतिगच्छति। अद्य प्रभृति भगवान् बिरसा मुण्डा इत्यस्य 50-अधिकैकशततमस्य जन्मजयन्ती समारोहस्य आरम्भः जायते। तावदेतस्मिन् अवसरे प्रधानमन्त्री बिरसा मुण्डा इत्यस्य सम्मानने स्मारकरूपस्य पणकस्य प्रैषचटिकायाः च प्रवर्तनं कुर्यात्। सहैव असौ आदिवासीसमुदायस्य उत्थानार्थं तेषां जीवनसमुन्नयनार्थं च तदीयक्षेत्रेषु 40,600-600-कोटिरूप्यकाणां विकासपरियोजनानां समुद्घाटनं शिलान्यासं च कुर्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः जनजातीय गौरव दिवसावसरे राष्ट्रं सन्दिष्टवती। सहैव धरती आबा इत्यस्य अर्थात् भगवान् बिरसा मुण्डा इत्यस्य 50-अधिकैकशततम जन्मजयन्त्यवसरे वर्षपर्यन्तं समाचरिष्यमाणस्य महोत्सवस्य उद्घाटनमपि विहितवती। स्वीये सम्बोधने अनेकेषां जनजातीय महानायकानां कथानाम् उल्लेखं कुर्वती राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उक्तवती यत् प्रशासनस्य बहुप्रयत्नैः अधुना जनाः एतेषां जनजातीय स्वतन्त्रतावीराणां कथाभिः परिचिताः भवन्ति। में तिलका माझी तथा भगवान बिरसा मुंडा से लेकर लक्ष्मण नायक जैसे अनेक जनजातीय महानायकों की कहानियाँ सुनते हुई बड़ी हुई हूँ, लेकिन सामान्य लोगों के बीच उन महानायकों के विषय में इतनी जानकारी नहीं होती थी। सरकार के प्रयासों द्वारा अब जनजातीय स्वाधीनता सेनानियों की कथाओं से लोग भली भांति परिचित होने लगे हैं। राष्ट्रपतिवर्यया उक्तं यत् जनजातीयसमाजः आत्मीयतायाः समरसतायाः अस्माकं संस्कृतेः आधारः अस्ति इति। युगों युगों से जनजातीय समाज के लोग हमारे देश की सभ्यता और संस्कृति को समृद्धि बनाते रहे हैं। रामायण की कथा में हमारे समाज के शाश्वत जीवन मूल्य दिखाई देती है। अपने लंबे वनवास के दौरान प्रभु श्री राम जनजातीय समाज के लोगों के साथ उन्हीं की तरह रहे। भगवान श्री राम ने वनवासियों को अपनाया और वनवासियों ने प्रभु श्री राम को अपनाया। जनजातीय समाज का ये अपनापन और समरसता ही हमारी संस्कृति और सभ्यता का आधार है। डोमिनिका देशेन प्रधानमन्त्रिणे नरेन्द्र मोदिने स्वीय सर्वोच्च राष्ट्रीय सम्मान प्रदानपरं समुद्घोषणं विहितमस्ति। कोविड-19 इत्येतत् संक्रमणकाले डोमिनिका देशस्य साहाय्यार्थं डोमिनिका अवार्ड ऑफ ऑनर इति सर्वोच्च राष्ट्रीय सम्माननं प्रधानमन्त्रिणे प्रदास्यते। एतत् सम्माननं द्वयोः देशयोः सहभागितां सुदृढीकर्तुं डोमिनिका देशस्य कार्तज्ञं प्रदर्शयति।
प्रधानमंत्री नरेंद्र मोदी ऐषमः नवंबर मासस्य 16 दिनाङ्कतः 21 दिनाङ्कं यावत् नाइजीरिया ब्राजील गुयाना देशानां यात्रां करिष्यति। प्रधानमंत्री मोदी एक्स इत्याख्ये सामाजिकान्तर्जालपटले लिखितवान् यत् नाइजीरिया देशस्य हिंदी प्रेमिणः यथा मम यात्राम् उद्दिश्य उत्साहं प्रदर्शितवन्तः तेन हृदयं स्पृष्टम्। अहम् एतस्यै यात्रायै अतीवोत्सुकः अस्मि इति। प्रधानमंत्री नरेंद्र मोदी तावत् एतस्य यात्राविशेषस्य अवसरे तत्र यात्रायां तत्र असौ संलग्नः भविष्यति। प्रधानमंत्री नरेंद्र मोदी 16तः 21 दिनाङ्कं यावत् नाइजीरिया ब्राजीलिया गुयाना इत्येतस्य देशत्रयस्य यात्रां विधास्यति। एतदेव आलक्ष्य तत्र शिखरसम्मेलने असौ तत्र सहभागितां समाचरिष्यति। दिवसेषु एषु राजधान्यां नवदिल्ल्यां प्रदूषणं गंभीरस्तरीयमेव। दिल्ल्याः अधिकक्षेत्रेषु वायुगुणवत्तासूचकाङ्कः स्वास्थ्यदृष्ट्या 400 एव अङ्क्यमानः। आनन्दविहारे वायुगुणवत्तासूचकाङ्कः सर्वतः अधिकः नाम 70 स्तरीयः अंकितः जातः। अतः पटपड़गंज, अशोकविहार, विवेकविहार, जहांगीरपुरी, वजीरपुर, आरकेपुरम, पंजाबी बाग, नेहरूनगर, मुंडका इत्येतेषु क्षेत्रेषु अपि वायुगुणवत्तासूचकाङ्कः 60+400मितः अंकितं गतः। वस्तुतः वायुगुणवत्तासूचकाङ्कस्य स्तरः यदा 400 मानतः उपरि गच्छति तर्हि स्वास्थ्याय वायुः अतीव क्षतिकारकः उच्यते। एतस्मादिकारणात् स्वस्थः अपि जनः श्वासप्रश्वासादिकं समालक्ष्य रोगी भवितुमर्हति। एतादृश्यां परिस्थित्यां गतसप्ताहेषु राजधान्याम् एतत्समीपस्थेषु क्षेत्रेषु च वायोः अत्यन्तनिकृष्टस्थितिः गम्भीरः चिन्ताजनकः च विषयः जातः अस्ति। दिल्ल्यां वायु प्रदूषणं तीव्रगत्या वर्धमानमस्ति। एतद्विलोक्य वायुगुणवत्ता प्रबन्धनायोगः अद्य ग्रैप इति श्रेणीकृतप्रतिक्रिया कार्याचरणयोजनायाः तृतीयचरणस्य कार्यान्वयनाय निर्णीतवान्। तृतीयचरणान्तर्गतं प्रदूषणविरोधि कठोरोपायाः प्रवर्तयिष्यन्ते। एतस्य उद्देश्यं कार्बनोत्सर्जनस्य न्यूनीकरणं, प्रदूषणजनितस्वास्थ्यक्षतेः न्यूनीकरणं च अस्ति। एतस्याः योजनायाः अन्तर्गतं प्रदूषणं न्यूनीकर्तुं ध्वंसन निर्माण कार्येषु तावत् प्रतिबन्धाः स्थापिताः भविष्यन्ति। दिल्ली प्रशासनस्य गंभीरप्रदूषणं विलोक्य कठोर दिङ्निर्देशाः ख्यापिताः सन्ति। प्रशासनेन दिल्ल्याः प्राथमिकविद्यालयेषु अन्तर्जालमाध्यमेन कक्षाः आचरितुं निर्देशाः दत्ताः सन्ति। सहैव निर्माणकार्येषु अपि प्रतिबन्धः स्थापितः। दिल्ली प्रशासनस्य निर्देशानुसारं दिल्ल्यां शिक्षानिदेशालयस्य, दिल्ली नगरनिगमस्य, नगरपालिकापरिषदः निजमान्यताप्राप्तविद्यालयेषु 5मी कक्षां यावत् कक्षाः अन्तर्जालमाध्यमेन प्रचालयिष्यन्ते। दिल्ल्यां धूमाभकारणात् उत्पन्नाम् अल्पदृश्यताम् आश्रित्य दिल्ली विमानस्थानकेन यात्रिकेभ्यः परामर्शात्मकं पत्रं निर्गतम् अस्ति। विमानस्थानकेन निर्गते परामर्शपत्रे कथितमस्ति यत् विमानस्थानके अल्पदृश्यतायाः सन्त्रासस्य निवारणाय यद्यपि अनेकाः प्रक्रियाः समाश्रिताः सन्ति, याभिः सर्वाणि विमानयानानि यथासमयं यथायथं च उड्डीयमानानि, तथापि अल्पदृश्यताकारणात् काश्चन विमानसेवाः विलम्बेन परिचाल्यमानाः इति। परं परामर्शपत्रेण विमानपरिचालनविषये नवीनतमसूचनासमवाप्तये सम्बद्धाः विमानसेवाः सम्पर्कार्थम् अनुरुद्धाः सन्ति। न्यायालयमित्रत्वं निर्वहन्ती अधिवक्त्री अपराजिता सिंहः उच्चतमन्यायालये दिल्लीगतं वायुप्रदूषणप्रवर्धनविषयम् उत्थापितवती। अपराजिता सिंहः अवदत् यत् न्यायालयेन निर्गताः आदेशाः न गम्भीरतया कार्यान्विताः दृश्यन्ते। अत एव दिल्ल्याः वायुस्तरः विषमयः भूत्वा अनारतं स्वास्थ्याय क्षतिकारकः जायमानः अस्ति इति। एतस्मिन् हि प्रकरणे उच्चतमन्यायालयपक्षतः ख्यापितं गतं यत् अग्रिमसोमवासरे यथायथं सम्बद्धवादश्रवणं करिष्यते इति। एप्पल समवायस्य आईफोन इत्येतस्य उत्पादस्य निर्यातेन उच्चस्तरीय सौविध्यसमन्वितानां दूरभाषयन्त्राणां निर्यातपरः प्राक्तनः स्वकीयाभिलेखः
ध्वस्तः अस्ति। आईफोन इत्यस्य भारतीयनिर्यातक्रमः प्रवर्तमानवित्तवर्षस्य अग्रवर्ति सप्तममासेषु प्रायः 60,000,कोटिरूप्यकाणां सकलाकलनं सृष्टवान्। 20-20-तमे वर्षे सम्बद्धायाः विशेषयोजनायाः आरम्भात् प्रभृति एप्पल इत्येतेन समवायेन आदिभारतमेव उच्चस्तरीयसौविध्यसमन्वितानां दूरभाषयन्त्राणां निर्माणम् आरब्धम्। एवं एप्पल इत्येष समवायः न केवलं भारतात् आईफोन इत्यस्य 14, 15, 16 इत्येतेषां क्रमाधृतानाम् उच्चस्तरीयसौविध्यसमन्वितानां दूरभाषयन्त्राणां निर्यातमात्रं करोति, प्रत्युत गतमासात् प्रभृति एव प्रो मैक्स इत्येतयोः प्रारूपयोः अपि सोत्पादनं निर्यातम् आरब्धवान् अस्ति। वस्तुतः ईदृशैः वृद्धिपरैः समाकलनैः प्रोत्साहितः समवायः एषः भारते स्ववाणिज्यं संवर्धयितुम् इतोपि उद्यतः। भारतीया नवीकरणीयोर्जाक्षमता आहत्य 200 गीगावाट् मितेः अपि अधिका जाता अस्ति। एषा महत्त्वपूर्णा वृद्धिः 30-2000तमवर्षपर्यन्तम् अजीवाश्मस्रोतोभ्यः 500 गीगावाट् संमितोर्जाक्षमताप्राप्तेः देशस्य महत्त्वाकाङ्क्षी नवीकरणीयोर्जालक्ष्यस्य अनुरूपमस्ति। केन्द्रीयविद्युत्प्राधिकरणानुसारेण अधुना नवीकरणीयोर्जाधृतविद्युदुत्पादनक्षमता 3-200 गीगावाट् मितेः अपि अधिका संवृत्ता अस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।